शिवाय नमः नित्यकल्पद्रुमो नमः ओम निश्चितपुरस्ताय नमः ओम दुर्गा वै दुर्गा या देवी सर्वभूतेषु विष्णुमती समदिता नमः तस्यै नमो नमः या देवी सर्वभूतेषु भूतेषु नित्या विष्णुमती समदिता नमः तस्यै नमो नमः या देवी सर्वभूतेषु चेतनविद्यते नमः तस्यै नमो नमः या देवी सर्वभूतेषु विद्युरूपेण समस्थिता नमः तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण समस्थिता नमः तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण समस्थिता नमः तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण समस्थिता नमः तस्यै नमो नमः